शुद्धा निष्कामधर्मैः प्रवरगुरुगिरातस्वरूपं परन्ते शुद्धं देहेन्द्रियादि व्यपगतमखिलव्याप्तमावेदयन्ते नानात्वस्तौल्यकार्ष्यादितु गुणज वपुः सङ्गतो ध्यासितन्ते वह्ने दारुप्रभेदेष्विव महदनुता दीप्तशाशान्ततादीम् आचार्याख्याधरस्तारणि समनुमिलच्चिष्यरूपोत्तरारम् आवेदोद्भासितेन स्फुटतरि परिबोधाग्निना दह्यमाने कर्मालीवासना तत्कृत तनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्या शिखिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायो नैकान्तात्यन्तिकास्ते कृषिवदगदषड्गुण्यषट्कर्मयोगाः दुर्वैकलैरकल्यापि निगमपथा सत्फलान्यप्यवाप्ता मत्ता स्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनुभयरहितो यत्परार्धद्वयान्ते तद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूपद्मनाभा एवं भावेत्पधर्मार्जितं बहुतमसां का कथा नारकाणां तन्मे त्वं छिन्दिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो याताख्यात्मन्ययस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतगति च विधातावती तावदेको भुङ्क्ते देहद्रुमस्तो विषयफलरसान्नापरो निर्व्यतात्मा जीवन्मुक्तस्मेव विन्दविति जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेः न छलगुमनःसशोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्टास्त्वयि कृतसकल प्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिलत्पत्रबोधस्तदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वां न जानन्ति केचित् कष्टं वञ्जश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलकलमलहरा दिव्यलीलावताराः सच्चेसाङ्गञ्चरूपं तव न निगदितं तान्न वाचं प्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रि प्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे तत्प्रपूजानतु नितं यूयान्मे तत्प्रपूजानतिनुति गुणकर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाढ्यां भवतु भवभुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां तत्प्रेमादत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यन्ते दानहोम व्रतनियमतपःसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः
किल सुकृतितमा प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूयः स्वपि बहुमनुषे भक्तिमेव स्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश।